इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेशचन्द्र शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने उत्तर प्रदेशस्य राजधान्यां लखनऊ नगरे आरक्षि महानिदेशकानां आरक्षि महानिरीक्षकानां च 56वें सम्मेलने भागं गृहीतवान्। राजस्थानस्य मुख्यमंत्री अशोक गहलोतः अद्य स्वीय मंत्रिमण्डले परिवर्तनं विधास्यति। 250वां अन्ताराष्ट्रिय चलचित्र महोत्सवः गतदिने गोवा नगर्यां भव्योद्घाटन समारोह पूर्वकः समारब्धः। मार्टिन स्कोर्सेज़ा, स्टीवन ज़ाबो इत्येतौ निर्मातृ निर्देशकौ सत्यजीत रे लाइफटाइम अचीवमेंट अवार्ड इत्याख्येन सम्मानेन सभाजितौ। राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 42,00,000 षोडशकोट्युत्तर एकार्बुदमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। अपि च क्रीडा वार्तासु भारत न्यूजीलैण्डयोः मध्ये क्रीड्यमानायाः 20-20 क्रिकेट स्पर्धा मालिकायाः अन्तिमा तृतीया च स्पर्धा अद्य कोलकातायाः ईडन गार्डन इति क्रीडांगणे समायोजयिष्यते। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी गतदिने उत्तर प्रदेशस्य राजधान्यां लखनऊ नगरे आरक्षि महानिदेशकानां आरक्षि महानिरीक्षकानां च 56वें सम्मेलने भागं गृहीतवान्। प्रधानमन्त्री श्रीमोदी शुक्रवासरे राजधानीं लखनऊ नगरं सम्प्राप्तः। श्रीमोदी एतस्य सम्मेलनस्य सर्वेषु सत्रेषु भागं गृहीष्यति। केन्द्रीयः गृहमन्त्री अमितशाहः एतदुपवेशनं समुद्घाटितमासीत्। एतस्य सम्मेलनस्य समापनम् अद्य भविष्यति। राजस्थानस्य मुख्यमंत्री अशोक गहलोतः अद्य स्वीय मंत्रिमण्डले परिवर्तनं विधास्यति। शपथग्रहण समारोहः अद्य जयपुरस्थे राजभवने सायं 4 भविता। एतत् समारोहान्तर्गतं 11 विधायकाः मंत्री परिषद मंत्री रूपे शपथं ग्रहीष्यन्ति, तत्रैव 4 विधायकाः राज्य मंत्री रूपे शपथं ग्रहीष्यन्ति, 3 मंत्रिणश्च मंत्री परिषद मंत्री रूपे प्रोन्नताः करिष्यन्ते। प्रदेश कांग्रेस दलीयोपवेशनम् अद्य मध्याह्ने 2 आकारितम्। तदनन्तरं अग्रिमाः निर्देशाः प्रसारयिष्यन्ते। मंत्रिमण्डले परिवर्तनात् पूर्वं गतदिने गहलोत मंत्रिमण्डलस्य सर्वे मन्त्रिणः त्यागपत्रं दत्तवन्तः। 25वां अन्ताराष्ट्रिय चलचित्र महोत्सवः गतदिने गोवा नगर्यां भव्योद्घाटन समारोह पूर्वकः समारब्धः। मार्टिन स्कोर्सेज़ः, स्टीवन ज़ाबो इत्येतौ निर्मातृ निर्देशकौ सत्यजीत रे लाइफटाइम अचीवमेंट अवार्ड इत्याख्येन सम्मानेन सभाजितौ। एतस्मिन् अवसरे गोवा प्रदेशस्य मुख्यमंत्री प्रोक्तवान् यत् भारते कीर्तिमत् रूपेण सूच्यौषध प्रदानानन्तरं सम्प्रति जनाः चलचित्र जगतः आनन्दावसरं प्राप्तुं शक्नुवन्ति। भारतीया चलचित्र अभिनेत्री हेमा मालिनी भारतीय चलचित्र व्यक्तित्व पुरस्कारेण सभाजिता। केन्द्रीयः सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः रचनात्मक क्षमताधारकेभ्यः 75 युवभ्यः स्पर्धां समारब्धवान्। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 42,00,000 एकार्बुदमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। अन्ते च क्रीडा वार्तासु भारत न्यूजीलैण्डयोः मध्ये क्रीड्यमानायाः 20-20 क्रिकेट स्पर्धा मालिकायाः अन्तिमा तृतीया च स्पर्धा अद्य कोलकातायाः ईडन गार्डन इति क्रीडांगणे समायोजयिष्यते। स्पर्धायां सायं 7 प्रारब्धा भविष्यति। श्रृंखलायाम् अस्यां साम्प्रतं यावत् भारतीय दलं 2-0 इत्यन्तरालेन अग्रेसरत्वं भजते इति वार्ताः।